पितृस्तोत्र। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ज्ञानिनां दिव्यचक्षुषाम्। इंद्रादीनां च नेतारो दक्षमारीच योस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां मुनिद्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् पितॄनप्सु ददावपि। नक्षत्राणां ग्रहाणां च वायवग्नोर्भसस्तथा द्यावा पृथिव्यश्च तथा नमस्यामि कृताञ्जलि। देवर्षीणां जनितॄंश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलि। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे च योगचक्षुषे। सोमधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत् एतदशेषतः ये तु तेजसी चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः।